अस्मत्श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। नमः कणादगौतमादिभ्यः तर्कविद्यासम्प्रदायकर्तृभ्यः वंशऋषिभ्यः नमो महद्भ्यो गुरुभ्यः। अस्माकं विदितमेव अन्नन् भट्टेन तर्कसङ्ग्रहः इति ग्रन्थः कृतः। इतः तर्कसङ्ग्रहप्रारम्भे शिष्याणां प्रथमं तर्कसङ्ग्रहः एव पाठ्यते। अतः तत्र अन्नभट्टैः निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति प्रार्थनाश्लोकः मङ्गलाचरणमस्ति। तत्र विश्वस्य एषं जगतः नियन्तारः भगवन्तं हृदि अस्माकं हृदये निधाय नितरां ध्यात्वा सम्यक् ध्यानं कृत्वा गुरुवन्दनं विधाय अस्मद्गुरोः वन्दनं च कृत्वा तर्कसङ्ग्रहः क्रियते। मया अन्नभट्टेन तर्कसङ्ग्रहः इति ग्रन्थः क्रियते। किमर्थम् इत्युक्ते बालानां सुखबोधाय। बालानाम् इत्युक्ते न तु स्तनभेद बालः इत्युक्ते यद्यपि इतरशास्त्रेषु निष्णातः स्यात्, किन्तु तर्कशास्त्रे इदानीमेव प्रवेशं कृतवान्, न्यायशास्त्रे इदानीमेव प्रवेशं कृतवान्, सः तस्य शास्त्रार्थे बालः एव भवति। तादृशबालानां सुखबोधाय सुखेन अवगमनार्थम् अन्यग्रन्थाः सन्ति, किन्तु विस्तृतया अवगमनं क्लिष्टं भवति। अतः सुखेन सुलभतया अवगमनार्थं मया तर्कसङ्ग्रहः क्रियते इति मङ्गलाचरणमस्ति अन्नभट्टे। अन्नभट्टैः तैरेव स्वस्य लिखिततर्कसङ्ग्रहग्रन्थस्य दीपिका इति व्याख्या अपि रचितमस्ति। तदेव तत्र प्रार्थनाश्लोकः एवम् अस्ति: विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरं गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। विश्वेश्वरं विश्वश्रेश्वरं परमेश्वरं साम्बमूर्तिम् अम्बया सहितं मूर्तिम् उमया सहितं मूर्तिम् अन्यदा अर्धनारीश्वरं प्रणिपत्य नमस्कृत्य गिरां गुरुम् इत्युक्ते समस्तशास्त्राणाम् उपदेष्टा ईश्वरः भवति। ईश्वरस्य डमर्केनैव ओं रोलके एवम् अयोचितशब्दाः अपि वर्णाः अपि आगताः इति अस्माभिः दृष्टमेव अस्ति। अतः गिरां गुरुम् इति ईश्वरस्यापि विशेषणं भवितुम् अर्हति। केषुचित् पुस्तकेषु गिरं गुरुम् इत्यपि वर्तते। गिरम् इत्युक्ते गीः इत्युक्ते वाणी भवति। गिरम् इत्युक्ते वाणीं सरस्वतीं प्रणिपत्य नत्वा गुरुम् अस्मद्गुरुं च नत्वा इति तत्र स्वीकरणीयं भवति। तर्कसङ्ग्रहदीपिका नाम्नीं कीदृशः ग्रन्थमस्ति? टीका व्याख्यारूपितां ग्रन्थं पूर्वे अहं करोमि। किमर्थं? शिशुहितम्। अत्रापि शिशुः इत्युक्ते न स्तनधेयः। न्यायशास्त्रे तर्कशास्त्रे प्रवेशदीपिकां पठितुम् उद्युक्तः। शिशुहितं तस्य हितार्थम् अहं तर्कसङ्ग्रहदीपिकां कुर्वे इति प्रतिज्ञां करोति अन्नभट्टः। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं शिष्टाचार अनुमितश्रुतिबोधितकर्तव्यताकम् इष्टदेवतानमस्कारलक्षणं मङ्गलं शिष्यशिक्षार्थं निबध्नन् चिकीर्षितं ग्रन्थादौ प्रतिजानीते। किमर्थं? चिकीर्षितस्य कर्तुम् इच्छा, चिकीर्षा ग्रन्थं कर्तुम् इच्छा आसीत्, तस्य ग्रन्थस्य निर्विघ्नपरिसमाप्तिः स्यात्, विघ्नैर्विना परिसमाप्तिः स्यात् इति इच्छया शिष्टाचार अनुमितश्रुतिबोधितकर्तव्यताकम्। शिष्टः इत्युक्ते वेदोक्तप्रकारेण धर्माचरणवान् इति वक्तुं शक्यते। शिष्टानाम् आचारः इत्युक्ते तेषां कृतिमत्वं सर्वमपि आचारः शिष्टाचारः। शिष्टाचारेण अनुमिता इत्युक्ते अनुमतिं प्राप्त इत्यपि वक्तुं शक्यते। अनुमतीय तादृश श्रुतिबोधिता
वेदबोधितकर्तव्यताकम् एवं ग्रन्थारम्भो करणीयम् इति देवतानमस्कारलक्षणं मङ्गलं। देवतायाः नमस्कारं तादृशः मङ्गलं करोतु। किमर्थं ग्रन्थे तस्य निबन्धनमासीत्? मङ्गलं करोतु, पुस्तकप्रारम्भे गृहे पूजां करोतु, मङ्गलं करोतु, नमस्कारं करोतु इति पूर्वपक्षः वदति इति अत्र एव समाधानमपि दत्तं। शिष्यशिक्षार्थं तेषां शिष्याः अपि एवमेव कुर्युः ग्रन्थारम्भे, एवमेव परम्परा भवतु इति निबध्नन् ग्रन्थारम्भे श्लोकं निबन्धनं कृत्वा चिकीर्षितं ग्रन्थादौ प्रतिजानीते, ग्रन्थादौ ग्रन्थस्य आदौ प्रारम्भे प्रतिजानीते निधाय इति, निधाय हृदि विश्लेषणम्। अत्र वेदबोधितकर्तव्यताकम् इष्टदेवता नमस्कारलक्षणम्। यदि वयं पश्यामः अस्माकं पुराणेषु इतिहासेषु काव्येषु सर्वत्र किं भवति, तत्र तु मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि इति मध्ये अपि मङ्गलाचरणं भवति, अन्ते अपि मङ्गलाचरणं भवति। अत्र तु मङ्गलं तु आदौ क्रियते। मङ्गलमपि त्रिविधं भवति, नमस्कारात्मकं भवति, आशीर्वादात्मकं भवति, वस्तुनिर्देशात्मकं च भवति। अस्माकं परिचितः कविः कालिदासः खलु, सः रघुवंशकाव्ये वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति पार्वती परमेश्वरौ स्तुत्वा नत्वा प्रारम्भं करोति रघुवंशमहाकाव्ये। स एव कालिदासः यदा अभिज्ञानशाकुन्तले किं वदति, या सृष्टुराद्या वहति विधियुक्तं याः विद्या च होत्री ये ते कालं विधत्तः श्रुतिविषयगुणा या स्थिताभ्याप्ते विश्वम् यामाहुः सर्वभूतप्रकृतिरिति या प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरोधवस्ताभिरष्टाभिरीशः इति ताभिः प्रत्यक्षाभिः अष्टाभिः तनुभिः ईशः वः अवतु इति आशीर्वादात्मकं कृतम्। सः कुमारसम्भवे तु अस्त्युत्तरस्यां ऋषिदेवतात्मा हिमालयो नाम नगाभिराजः पूर्वापरोतो यमिधीवगाह्य स्थितपृथिव्या इव मानदण्डः इति हिमालयं निर्देशनं कृत्वा एवं मङ्गलं त्रिविधं भवति। अत्र मङ्गलं कृतं इष्टदेवता मङ्गलाकं विश्वेश्वरम् इति द्वयं तर्कसङ्ग्रहे अपि दीपिकायामपि कृतं। तस्य इष्टदेवं अन्नम्भट्टस्य इष्टदेवं काशीविश्वनाथः भवेत्, अतः कृतं। तथा इदानीं पूर्वपक्षः आगच्छति। पूर्वपक्षः इत्युक्ते वादी भद्रं न पश्यति इत्युक्ते वादी सः भवति यः नैयायिकः किमपि वदति, नैयायिकः सिद्धान्तवादी इत्यपि उच्यते उत्तरपक्षः, यतः उत्तरं ददाति समाधानं ददाति तदनन्तरम्, अतः उत्तरपक्षः इत्युक्ते पूर्वपक्षः कः भवति, वादी भद्रं न पश्यति इति यद्यपि नैयायिकः वदति तत्र दोषदर्शनं करोति, दोषदर्शनमेव तस्य प्रयोजनं भवति। सः वदति न, मङ्गलस्य समाप्तिसाधनत्वं नास्ति, मङ्गलं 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 किमर्थं मङ्गलं कृतम् इत्युक्ते निर्विघ्नपरिसमाप्त्यर्थम् इत्युक्तं। ग्रन्थस्य परिसमाप्तिः कथं भवति, विघ्नः यदि नश्यति चेत् भवति। अतः अस्माकं मङ्गलं विघ्नानां नाशाय कारणं भवति। तादृशविघ्ननाशनानन्तरं विघ्नः नास्ति इति कारणम् अस्माकं ग्रन्थपरिसमाप्तेः कारणमपि भवति इति। तदा समाप्तिसाधनत्वं कुत्र अस्ति, भवान् किं वदति, यतः मङ्गले कृतेपि कादम्बर्यादौ निर्विघ्नपरिसमाप्ति अदर्शनात्। कादम्बरी अस्ति खलु, आशुमहासेन लिखितं कादम्बरी अस्ति खलु, तत्र मङ्गलाशासनं कृतं, मङ्गलं कृतं, तत्र ग्रन्थस्य परिसमाप्तिः न भवति खलु, परिसमाप्तिः अदर्शनात्। यद्यपि तस्य पुत्रेण तत् कृतम् आसीत् तदापि हर्षेण न कृतं खलु, समाप्तिः न स्यात् खलु। अतः तत्र किमर्थं भवान् वदति मङ्गले कृते विघ्नः नास्ति, विघ्नः नश्यति, विघ्ननाशेन परिसमाप्तिः भवति इति कथं वदति, मङ्गलं तु कृतं कादम्बर्यां, किन्तु ग्रन्थस्य परिसमाप्तिः नास्ति इति एकः वादः। अन्यत् वादः किं भवति, अन्यः वादः
मङ्गलाभावेपि किरणावल्यादौ समाप्तिदर्शनात् किरणावली इत्यादि पुस्तकेषु मङ्गलं न कृतं। मङ्गलं न कृतम् इति चेदपि तत्र पुस्तकस्य ग्रन्थस्य परिसमाप्तिः आसीत्। अतः अन्वयव्यतिरेकव्यभिचारात् अन्वयव्यतिरेकव्यभिचारम् अत्र अस्ति। अन्वयव्यभिचारम् इत्युक्ते अन्वयसहचारः व्यतिरेकसहचारः, अन्वयव्यभिचारः व्यतिरेकव्यभिचारः इति वयं वदामः। यदा नैयायिकशास्त्रे अस्माकं शास्त्रे कार्यं यदि उद्भवति चेत् तत्र कारणम् आवश्यकं भवेत्। कारणेनैव कार्यं भवति। तत्सत्त्वे तत्सत्त्वे कारणसत्त्वे कार्योत्पत्तिः भवति। तदभावे कारणसत्त्वे यदा कार्य उत्पत्तिः कार्यं भवति इत्युक्ते तत्सत्त्वे तत्सत्त्वम् इत्युक्ते तत्तु अन्वयसहचारः। कारणमपि अस्ति, तेन कारणेन कार्यमपि आसीत् इति अन्वयसहचारः भवति। तदभावे तदभावः, कारणाभावे तत्र कार्याभावः अपि स्यात्। एवमेव तत्र व्यतिरेकसहचारः भवति। किन्तु अत्र व्यत्यस्तम् आसीत् खलु। यत्र मङ्गलं कारणम् आसीत् तदापि ग्रन्थपरिसमाप्तिः कार्यं न आसीत्। अतः अन्वयव्यभिचारः अत्र सम्प्राप्तः इति। तदा किरणावल्यादौ तु मङ्गलं न कृतं, कारणं नास्ति। तथापि कारणाभावे अपि कार्यं परिपूर्णम् आसीत्। अतः व्यतिरेकव्यभिचारमपि अस्ति, अन्वयव्यभिचारमपि अस्ति, व्यतिरेकव्यभिचारमपि अस्ति इति चेत् न प्रारभ्य अस्माकं सिद्धान्तवादिनः मतं भवति। नैयायिकः तस्य प्रश्नः कृतः खलु पूर्वपक्षे, तस्य नैयायिकः किं वदति इति। कादम्बर्यादौ विघ्नबाहुल्यात् समाप्ति अभावः। कादम्बर्यादौ तु विघ्नबाहुल्यम् आसीत्। यद्यपि अस्माकं कार्यं भवति तत्र प्राग्जन्मसु कृत अदृष्टफलेन सुकृत दुष्कृतफलेन भवति, तत्र अदृष्टं न स्यात्। अतः तादृश तत्र ग्रन्थपरिसमाप्त्यर्थम् आवश्यकसामग्री तत्र न स्यात्। तावत् विघ्नानां बाहुल्यम् अत्र उत्पन्नं। विघ्नानां बाहुल्यम् उत्पन्नं चेत् तादृशविघ्नानां बाहुल्य निवारणार्थं नाशार्थं मङ्गलमपि तावत् बलवत्तरं भवेत्। तावत् बलवत्तरं मङ्गलं नासीत् खलु तत्र। अत एव विघ्नबाहुल्यात् तत्र बलवत्तरं मङ्गलं नास्ति इति कारणाभावः। अतः तत्र ग्रन्थसमाप्तिः नास्ति इति कार्याभावः। कारणाभावे कार्याभावः, तदभावे तदभावः। एतत् व्यतिरेकसहचारः। अत्र तु व्यभिचारः न दृश्यते खलु इति। भवतु किरणावल्यादौ तु ग्रन्थात् बहिरेव मङ्गलं कृतम्, अतः न व्यभिचारः। ग्रन्थात् बहिः एव ग्रन्थे सः मङ्गलं कृतवान् आसीत्, किन्तु ग्रन्थे आदौ न निबन्धनं कृतं तेन मङ्गलं। अतः पितरं वा मातरं वा गुरुं वा चैत्यप्रासादं वा किमपि तस्य एवं वस्तुनिर्देशमपि कर्तुं शक्यते खलु मङ्गलम् इत्युक्ते। सर्वं या आशीर्वादात्मकमपि कर्तुं शक्यते स्वशिष्याणां, तदपि कर्तुं शक्यते। शिष्यान् तत्र आशीर्वादं दत्त्वा आगच्छेत्, एवं तत्र किमपि स्यात्। तदेव यतः अन्यदा तु ग्रन्थसमाप्तिः न स्यात्, कारणं तत्र अवश्यम्। अतः ग्रन्थात् बहिः किञ्चित् कृतम् अस्ति, न किञ्चिदपि न कृतम् इति पूर्वपक्षस्य वादः। तदा किं वदति नैयायिकः, तादृशः नास्ति। यद्यपि अस्मिन् जन्मनि चार्वाकः न कृतः इत्येव वयम् अङ्गीकुर्मः इत्येव भवति, किन्तु प्राग्जन्मसु सः चार्वाकः एव इति निर्बन्धः नास्ति खलु। प्राग्जन्मसु तेन मङ्गलानि कृतानि सन्ति, तादृशमङ्गलम् इदानीं फलदायकः स्यात्। अत एव तस्य ग्रन्थस्य परिसमाप्तिः आसीत् इति नैयायिकानां वादः। अतः तस्य समीपे मङ्गलम् अस्ति, प्राग्जन्मसु कृतमेव भवतु, मङ्गलम् अस्ति। अतः तस्य ग्रन्थस्यापि परिसमाप्तिः, अन्वयसहचारः एव, अत्र व्यभिचारः नास्ति खलु इति नैयायिकानां वादः। तदा पूर्वपक्षः वदति, ननु मङ्गलस्य कर्तव्यत्वे किं प्रमाणम् इति चेत् पर्यन्तं पूर्वपक्षिणः न इति आरभ्य
तस्य मतखण्डनं नैयायिकः पुनः कथयति। मङ्गलस्य कर्तव्यत्वे मङ्गलं करणीयम् इत्यस्य प्रमाणं किमस्ति भवतः समीपे इति तस्य वादः। तदा न शिष्टाचार अनुमितश्रुतेरेव प्रमाणत्वात् नैयायिकः वदति शिष्ट आचार अनुमितश्रुतेरेव प्रमाणत्वात्। शिष्टाचारः इत्युक्ते अस्माभिः दृष्टमेव वेदोक्तविधानेन यः धर्माचरणं करोति सः शिष्टः भवति। तेषाम् आचारः शिष्टाचारः भवति। शिष्टाचारेण अनुमिता तदाचारेण यद् अनुमितीयं भवति तादृशश्रुतिः एव अत्र प्रमाणत्वात्। श्रुतौ किमस्ति समाप्तिकामो मङ्गलमाचरेत् इति श्रुतेः। इति श्रुतिः वर्तते समाप्तिकामः मङ्गलमाचरेत्। श्रुतिः कुत्र वर्तते इत्युक्ते इदानीं तु नोपलभ्यते। यथा वेदस्य सर्वभागाः तु इदानीम् उपलब्धम् अस्ति अस्माकं समीपे। तत् लुप्तम् आसीत् किन्तु तावत्काले तत्र अस्माकं ऋषिपरम्परा आदिकम् अस्ति खलु अस्माकं परम्परा अस्ति। परम्परायां तु एवमेव श्रुतिबोधितकर्तव्यताकं प्रचलिता श्रुतिबोधिता किमपि तत्र उक्तं चेत् कर्तव्यताकं तत्तु एवं प्रचलितं आसीत्। तादृशमेव अद्यापि मङ्गलं करणीयम् इति प्रचलितम् आसीत्। वयं यदि श्रुतेः इति भवान् अङ्गीकरोति प्रत्यक्षप्रमाणः नास्ति चेत् वयम् अनुमानप्रमाणं दर्शयामः। तथा हि मङ्गलं वेदबोधितकर्तव्यताकम् अलौकिक अभिगीतशिष्टाचारविषयत्वात् दर्शादिवत् इति। मङ्गलम् इति पक्षम् अस्माकं पक्षः। वेदबोधितकर्तव्यताकम् इति अस्माकं साध्यं भवति। तदा अलौकिक अभिगीतशिष्टाचारविषयत्वात् इति हेतुः दर्शादिवत् इति दृष्टान्तः तत्र वर्तते। मङ्गलं वेदबोधितकर्तव्यताकं खलु अस्माकं साध्यम् अस्ति। अलौकिक अभिगीतशिष्टाचारविषयत्वात् भवतु एतावत्पर्यन्तं भवन्तः शिष्टाचारम् इत्येव वदन्ति खलु। इदानीम् अलौकिक अभिगीत एतत् सर्वं किम् इत्युक्ते भोजनादौ व्यभिचारकारणात् अलौकिका इति। यदि शिष्टाचारं वदामः शिष्टाचारम् इत्युक्ते शिष्टाः अपि भोजनं कुर्वन्ति खलु जीवनार्थं तु सर्वे भोजनं कुर्वन्ति। तत्र अस्ति वा वेदबोधितकर्तव्यताकम् अस्ति वा? यदि भोजनविषये किञ्चित् उक्तं स्यात् किन्तु भोजनं करणीयमेव त्रिवारं द्विवारम् इति वेदबोधितकर्तव्यताकम् अस्ति वा? नास्ति खलु। तदा व्यभिचारं भवति। यतः व्यभिचारः इत्युक्ते हेतुः अस्तु साध्यं मास्तु। शिष्टाचारविषयत्वात् इति हेतुः अस्तु भोजनादिकं तत्र प्रविशतु किन्तु वेदबोधितकर्तव्यताकं मास्तु साध्यं मास्तु इत्यपि व्यभिचारः भवेत् तत्र। अतः अलौकिका इत्युक्ते भोजनादिक्रिया तु लौकिकक्रिया भवति अलौकिकक्रिया न भवति। अतः तत्र व्यभिचारवारणं भवतु। अलौकिकशिष्टाचारविषयत्वात् इत्येव अलं खलु इत्युक्ते अभिगीता इति पदस्य उपादानं किमर्थं कृतम् अत्र इति। गीतम् इत्युक्ते उक्तं भगवद्गीता अस्माभिः श्रुतं खलु भगवतः मुखतः आगता गीता इति। तदैव गीतम् इत्युक्ते वेदेन बोधितं उक्तं किमपि वक्तुं शक्यते। विगीतम् इत्युक्ते तत्र नोक्तम् इत्युक्ते निषिद्धेन उक्तं निषिद्धं भवति। तत्र निषिद्धं वेदनिषिद्धं विगीतं भवति। अविगीतम् इत्युक्ते वेदनिषिद्धं न स्यात्। अस्माकं शिष्टाचारविषये वेदनिषिद्धमपि न स्यात् लौकिकत्वमपि न स्यात्। तादृशशिष्टाचारविषयत्वात् वेदबोधितकर्तव्यताकं साध्यते। अतः अविगीतं किमस्ति इत्युक्ते यदि श्राद्धं कुर्यात् इति वेदे उक्तमेव अस्ति किन्तु केचन रात्रिश्राद्धं कुर्वन्ति। श्राद्धकरणं तु शिष्टाचारविषयमेव तत्र न कोऽपि सन्देहः। किन्तु केचन रात्रिश्राद्धं कुर्वन्ति चेत् रात्रौ श्राद्धं न कुर्यात् इत्यपि निषिद्धवाक्यम् अस्ति। रात्रौ श्राद्धं न कुर्यात् इति तादृशवेदनिषिद्धवाक्यम् अस्ति खलु। तत्र रात्रिश्राद्धं यदि कृतं चेत् तु श्राद्धं शिष्टाचारविषयत्वम् अतः वयं कुर्मः शिष्टाचारविषयत्वे रात्रिश्राद्धमपि आगच्छेत्। अतः एव तादृशं
नास्ति श्रुतिनिषिद्धं तत्र न भवेत् इत्यर्थमेव अविगीतपर्येण रात्रिश्राद्धादौ व्यभिचारः नश्यति व्यभिचारवारणः किन्तु आचारविषयत्वम् अलङ्कारं शिष्टाचारविषयत्वं किमर्थम् इत्युक्ते शिष्टपदं स्पष्टार्थं यतः आचारः शिष्टानाम् आचारः सम्यक् प्रवर्तनीयम् अस्ति न कुर्यात् निष्फलं कर्म जलताडनादिकं कुर्वन्ति निष्फलं कर्म कुर्वन्ति खलु तत् अङ्गीकृतं न भवति शिष्टाचारः केवल आचाराय केवल आचारः तत्र न स्वीक्रियते अतः शिष्टानाम् आचारः इति वक्तुमेव शिष्टम् इति पदं तत्र स्पष्टार्थं वक्तुम् आसीत् तदनन्तरं वदति तर्क्यन्ते प्रतिपाद्यन्त इति प्रतिपाद्यन्ते इति एकः तत्र प्रतिपाद्यन्ते इति तर्काः तर्क्यन्ते सम्यक् विमर्शान् कृत्वा तर्क्यन्ते प्रतिपाद्यन्ते एवमेव एतत् इति प्रतिपाद्यन्ते सम्यक् तत्र परामर्शः भवति विमर्शः भवति तदनन्तरं यद् सम्यक् रूपेण अवशिष्टं भवति तदेव प्रतिपाद्यन्ते तर्क्यन्ते प्रतिपाद्यन्ते इति तर्काः द्रव्यादिसप्तपदार्थाः तेषां सङ्ग्रहः संक्षेपेण स्वरूपकथनं क्रियते द्रव्यादिसप्तपदार्थाः जगति यावन्ति सन्ति सर्वमपि न्यायशास्त्रे सप्तपदार्थेषु अन्तर्भूताः भवन्ति सप्तपदार्थ अतिरिक्तं जगति न कोऽपि वर्तते अतः सप्तपदार्थाः तेषां सङ्ग्रहः समूहः तेषां सङ्ग्रहः संक्षेपरूपेण न तु विशदीकृत्य वदामः अत्र केवलं संक्षेपरूपेण स्वरूपकथनं इति तेषां स्वरूपः कथम् इत्येव उच्यते अत्र कथनं क्रियते कस्मै प्रयोजनाय किमर्थं कस्य प्रयोजनाय क्रियते इत्युक्ते सुखबोधाय सर्वेषां सुलभेन अवगमनार्थम् एव सुखेन अनायासेन बोधः पदार्थज्ञानं तस्मात् इत्यर्थः पदार्थज्ञानं किमर्थम् इत्युक्ते अस्माकं दर्शनानां मुख्यप्रयोजनं मोक्षः एव अवान्तरप्रयोजनं किमपि भवतु किन्तु मुख्यप्रयोजनं मोक्षः एव दर्शनानां मार्गाः भिन्नाः किन्तु गम्यस्थानं तु एकमेव यदि जगति यावन्ति वर्तन्ते सर्वमपि सप्तपदार्थाः इत्युक्ते सप्तपदार्थानां विषये यदि अस्माकं ज्ञानं भवति चेत् मोक्षं सुलभेन सिद्ध्यति इत्यर्थमेव अत्र अतः ननु बहुषु तर्कग्रन्थेषु सत्सु किमर्थम् अपूर्वग्रन्थः क्रियते इत्युक्ते भवतु तर्कशास्त्रग्रन्थाः अनेकाः सन्ति खलु पुनः तस्य किमर्थं ग्रन्थः नूतनग्रन्थस्य आवश्यकता इत्युक्ते बालानाम् इदानीमेव तर्कसङ्ग्रहे न्यायसङ्ग्रहे प्रविष्टाः तेषाम् अध्ययनार्थम् इच्छुकाः ये सन्ति तेषां सुखबोधाय एतत् ग्रन्थं क्रियते इति तेषाम् अतिविस्तृतत्वात् बालानां ततः सुखेन बोधः न भवति इति अर्थः इत्यर्थः इत्युक्ते अनेकग्रन्थाः सन्ति किन्तु ते तु विवरणपूर्वकं विशदाः विस्तृताः सन्ति तेषां विस्तृतग्रन्थम् आरम्भे एव अवगमनार्थं क्लिष्टमेव भवेत् इति कारणात् सुलभतया किञ्चित् अवगमनार्थं स्वरूपकथनेन सङ्ग्रहेण अस्माभिः अयं ग्रन्थः अत्र ग्रहणधारणपटुः बालः शिशुः इत्युक्तं खलु शिशुः इत्यस्यापि यः ग्रहणधारणपटुः बालः न तु वयसा बालः इति नास्ति यद्यपि उच्यते तत् स्वीकर्तुं ग्रहणशक्तिः धारणाशक्तिः यस्मिन् अस्ति स एव बालः तादृशः बालः अत्र विवक्षते न तु स्तनन्धयः एवं किं कृत्वा क्रियते इत्याह निधाय विश्वेशं जगन्नियन्तारं शिवं हृदि निधाय मनसि विश्वेश्वरं स्थापयित्वा नितरां स्थापयित्वा सर्वदा तद्ध्यानपरः ईश्वरध्यानपरः एव भूत्वा गुरूणां विद्यागुरूणां च वन्दनं कृत्वा नमस्कारं विधाय च कृत्वा एतत् मया उच्यते इति अन्नंभट्टेन उक्तम्
एतदेव मङ्गलाचरणस्य विषये किञ्चित् उक्तम्। अत्र विषयत्वम् इति किमर्थम् इति खलु। तथा विषयत्वम् इत्युक्ते वेदभूत अलौकिक अविगीत शिष्टाचार विषयत्वम् इति। विषयत्वं विधेयतावाचकं भवति। तत्र हेतुतावच्छेदकसम्बन्धेन यदि विधेयतार्थः विधीयते तत्र स्वर्गादिफलः न भवेत्। तत् कारणार्थमेव, अन्यथा स्वर्गफलार्थमपि एतत् क्रियते वा मङ्गलाचरणम् इति भवितुम् अर्हति। अत एव तत्र विषयत्वम् इत्यपि वक्तुमस्ति। धन्यवादः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।